अत्रिणात्वा कृमे हन्मी कन्वेन जमदग्निना कन्वेन जमदग्निना कन्वेन जमदग्निना विश्वापसोर्ब्रह्मणा हतः विश्वापसोर्ब्रह्मणा हतः विश्वापसोर्ब्रह्मणा हतः कृमीणागुं राजा कृमीणागुं राजा अप्येषागस्थपतिर्हतः अप्येषागस्थपतिर्हतः अथो माताथो पिता अथो माताथो पिता अथो स्थूरा अथो क्षुद्राः अथो स्थूरा अथो क्षुद्राः अथो कृष्णा अथो श्वेताः अथो कृष्णा अथो श्वेताः अथो आशातिका हताः अथो आशातिका हताः अथो आशातिका हताः श्वेताभिः सह सर्वे हताः श्वेताभिः सह सर्वे हताः आहरावद्य आहरावद्य श्रुतस्य हविषो यथा श्रुतस्य हविषो यथा सत्यम् तत्सत्यम् तत्सत्यम् यदमुह्यमस्य जम्भयोः यदमुह्यमस्य जम्भयोः आदधामि तथा हि तत् आदधामि तथा हि तत् खण्फण्मसि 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 ॐ